तर्हि किमुक्तं स्वथा इति स्वथा इत्यनेन क्रियायाम् इति नानुवर्तते इति सूचितं। तदस्याम् इति प्रकृते पुनरस्याम् इति ग्रहणात् इति। अस्तु तत् वयं विग्रहवाक्यं पश्यामः। तिलपातः अस्यां क्रियायाम्। तत्र वस्तुतः बालमनोरमायां कश्चन मुद्रणदोषः अपि अस्ति। वस्तुतः क्रीडायाम् इति निवृत्तम् अस्ति, क्रियायाम् इति निवृत्तं नास्ति। क्रिया अस्ति एव अत्र पश्यतु, अत्र पश्यतु, स्वधा शब्दः इत्र स्वधा इत्यनेन क्रियायाम् इति न अनुवर्तते इति अत्र दृश्यते। क्रीडायाम् इति अस्ति वस्तुतः, भवतां पुस्तके किमिति अहं न जानामि, परन्तु अत्र यद् टेक्स्ट् यद् पुरतः PDF अस्ति तत्र मुद्रणदोषः अस्ति। क्रीडायाम् इति वस्तुतः तत्र आवश्यकमस्ति। अस्तु, तर्हि कथं भवति इदानीं तिलपातः अस्यां क्रियायां वर्तते इति। तिलपातः इति पितॄणां कृते श्राद्धादिकं करोति, तदा तिलसमर्पणं भवति, तिलं स्थापयति। तत्र यज्ञ श्राद्धकार्येषु तिलस्य विनियोगः भवति। तर्हि तिलं पातयति, तत्र तेन तिलपातः इति वदति, तिलपात। तर्हि तिलपातः अस्यां क्रियायां वर्तते इति अर्थे तिलपातशब्दात् ञप्रत्ययः, तिलपात अ। पुनः मुमागमः भवति, तर्हि तिल म पात, तिल म पात। तस्य अनुस्वारः भवति, मकारस्य अनुस्वारः भवति खलु, मूनुस्वारः। तर्हि पुनः अनुस्वारस्य पुनः यही परसवर्णः इति पुनः तैलं पादः। तर्हि अनुस्वारे परसवर्णे तैलं पात अ, यस्य तिलपात तिलं पात अ, आदिवृद्धि, तैलं पात अ, तैलं पात अ, यस्य इति च इति अकारलोपः, तैलं पात अ, तैलं पात। तैलं पात इति शब्दः भवति, तैलं पात, तैलं पात इति भवति। रैट्। तत्र भिन्न भिन्न अर्थे भवति इति अहं पूर्वमेव उक्तवान्। इदानीं समानार्थः न भवति। तदधीते तद्वेद इति सूत्रम्, तदधीते तद्वेद। तदधीते कस्यचित् तस्य अध्ययनं करोति इति तदधीते इत्यर्थे, तद्वेत्ति तद्विषयं सः जानाति इत्यर्थे वा, तदधीते इत्यर्थे तद्वेत्ति इत्यर्थे च द्वितीयान्तात् अणादयः स्युः इति। अध्ययनम्, अध्ययनं नाम किमस्ति? तदधीते। अध्ययनं नाम गुरुमुखात् अक्षरानुपूर्वीग्रहणम् अध्ययनम् इति अस्ति। पठनं नाम भिन्नं भिन्नं भवति, परन्तु अध्ययनशब्दस्य भिन्न विवरणमस्ति। किमस्ति? गुरुमुखात् अक्षरानुपूर्वीग्रहणम्, एकैकम् अक्षरं पठति उपविश्य, तदस्ति अध्ययनं। शब्दार्थज्ञानं, शब्दार्थज्ञानं वेदनं। वेदनं नाम शब्दार्थयोः ज्ञानम्। एतेन अध्ययन विधिः
अर्थज्ञानपर्यन्तम् इति कतिपयमीमांसकोक्तिः परास्ता। अत्र अध्ययनशब्दस्य अर्थः अर्थज्ञानपर्यन्तम् इति अध्ययनविधिः अर्थज्ञानपर्यन्तम् इति कतिपय मीमांसकोक्तिः परास्ता। अध्ययनं नाम केवलम् अर्थज्ञानविधि एव अस्ति इति तथा नास्ति। अध्ययनं नाम केवलम् अर्थज्ञानपर्यन्तं नास्ति। अध्ययनं नाम किमस्ति? गुरुमुखात् अक्षरानुपूर्वीग्रहणम् अध्ययनम् इति। अस्तु, यथा च एतत् तथा अध्वरमीमांसा कुतूहलवृत्तौ प्रपञ्चितम् अस्माभिः। अस्तु, तत्र तर्हि तदधीते इत्यर्थे तद्वेत्ति इत्यर्थे च द्वितीयान्ताद् अणादयः स्युः इत्यर्थः। यथा उदाहरणाय यः कोऽपि इदानीं भवन्तः सर्वे व्याकरणम् अधीते, तेन कारणेन भवन्तः सर्वे वैयाकरणाः। व्याकरणं यः जानाति वेद सोऽपि वैयाकरणः, यः व्याकरणं पठति सोऽपि वैयाकरणः, यः व्याकरणं जानाति सोऽपि वैयाकरणः। व्याकरणम् अधीते वेद वा वैयाकरणः इति व्याकरणशब्दात् व्याकरणम् अधीते वेद इत्यर्थे अण् प्रत्ययः भवति। अण् प्रत्ययः भवति। व्याकरण अण्। सप्तमाध्यायस्य तृतीयपादस्य तृतीयं सूत्रं न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति समासप्रकरणे आगतं सूत्रमस्ति। न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच्। वि आ कृ अस्ति खलु, वि आ कृ व्याकरण। तर्हि तत्र एतेन सूत्रेण किं भवति? तत्र ऐच् आगमः भवति। ऐच् आगमः भवति आदिवृद्धेः पूर्वम्। ऐच् आगमः भवति चेत् न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति भवन्तः अनन्तरं समासप्रकरणे द्रष्टुं शक्नुवन्ति। सप्तमाध्यायस्य तृतीयपादस्य तृतीयं सूत्रमनन्तरं पश्यतु। तत्र एतेन सूत्रेण आदिवृद्धिनिषेधः भवति। आदिवृद्धिनिषेधः भूत्वा तत्र व्याकरणम् इत्यत्र यकारात् पूर्वं किं भवति? ऐच् आगमः भवति। ऐ आगमः भवति। तर्हि किं भवति? ऐच् आगमः भवति चेत् व ऐ या करण इति भवति। व ऐ या करण। तर्हि वैयाकरण इति भवति। व ऐ वै याकरण वैयाकरण इति शब्दः भवति। वैयाकरण इति भवति। तर्हि वैयाकरण इति भवति चेत् तत्र एवं भवति वैयाकरण इति। पुनः सुप्रत्ययमादेशे पूर्वमेव व्याक्रियन्ते शब्दाः अनेन इति व्याकरणम्। व्याकरणशब्दस्य व्युत्पत्तिः किमस्ति? व्याक्रियन्ते शब्दाः अनेन इति व्याकरणम्। वि उपसर्ग आ उपसर्गपूर्वक कृ धातोः करणार्थे ल्युट् प्रत्ययः। वि उपसर्गपूर्वक आ उपसर्गपूर्वक कृ धातोः करणार्थे ल्युट् प्रत्ययः। युवोरनागौ इति अनादेशः। करणं कृ अन गुणः अचोजनिति कर्
अनकरण करण व्याकरणम् इति भवति। तर्हि तत् अधीते तद्वेद इति अर्थे एवम् अणादयः प्रत्ययाः स्युः इति उक्तम्। क्रतु क्रतुक्तादिसूत्रान्तात् ठक् इति क्रतुक्तान्त क्रतुक्तादिसूत्राद् सूत्रान्तात् ठक् एक मिनिट किमिति भवती एतत् करोतु अनम्यूट कृत्वा वदतु। सिम्रन् किमपि उक्तवती वा न कस्यापि ध्वनिः श्रुता इव भासते मम तेन अहं पृष्टम्। अस्तु अस्तु क्रतुक्तादि सूत्रान्तात् ठक् इति पदच्छेदः तदधीते तद्वेद तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च तदधीते तद्वेद तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। तर्हि अत्र किं किं भवति इति वयं पश्यामः। क्रतुविशेषवाचिनामेव इह ग्रहणम् इति अस्ति प्रथमं। ग्रह अर्थात् किं क्रतुविशेषः इत्युक्ते यज्ञविशेषः। अनन्तरं तत्र यज्ञविशेषार्थकबोधकमस्ति। अत्र केवलं यज्ञपरकं नास्ति क्रतु। क्रतु इति तत्र यज्ञविशेषार्थबोधकमस्ति। तदेव क्रतुविशेषवाचिनामेव ग्रहणम्। किमस्ति क्रतुविशेषवाचिनामेव इह ग्रहणं विशेष क्रतु केवलम् एतत् नास्ति। अनन्तरं तस्य द्वितीया समर्थ मुख्यार्थक क्रतुवाचक शब्दात् ज्ञाता इत्यर्थे अथवा यज्ञप्रतिपादक ग्रन्थपरक क्रतुवाचकः तदेव तत्र वदति तेभ्यः मुख्यार्थेभ्यः वेदितरि वेदिता वेदितृशब्दः वेदितृशब्दस्य सप्तमी एकवचनं वेदितरि इत्युक्ते यः ज्ञाता इत्यर्थे ज्ञातरि तत्प्रतिपादक ग्रन्थपरेभ्यस्तु अध्येतरि अर्थात क्रतुविशेष प्रतिपादक ग्रन्थपरेभ्यस्तु तस्य अध्यातारः इति अध्येतरि अर्थात तादृश प्रतिपादक ग्रन्थानां विषये चेत् तेषां ग्रन्थानाम् अध्येतारः इत्यर्थे। एकं तु ज्ञातारः अपरं तु अध्येतारः। वेत्ति इति अस्ति खलु वेत्ति अनन्तरम् अधीति तर्हि अध्येतारः एकः वेदितारः अपरः। एतयोः द्वयोः अपि अर्थे किं भवति अर्थयोः किं भवति तत्र ठक् प्रत्ययः भवति इति अस्ति। तर्हि उक्त किं वदामः उक्तग्रन्थादीनां पुनः क्रतु उक्तादि सूत्रान्तात् तत् क्रतुविषयः उक्तः। इदानीम् उक्तान्तशब्दः उक्तादि सूत्रान्तात् इति अस्ति। सामविशेषस्य उक्तसंज्ञा अस्ति। साम इत्यर्थे उक्तसंज्ञा। अग्निष्टोमादिशब्दाः क्रतुविशेषेषु मुख्याः
तत्प्रतिपादकग्रन्थेषु ते गौणाः तत्र क्रतुविशेषात्मकमुख्यार्थकेभ्यः अग्निष्टोमादिशब्देभ्यः वेदितरि प्रत्ययाः इति। मनोरमा मनोरमां पश्यति चेत् किञ्चित् पश्यतु। अग्निष्टोमादिशब्दाः क्रतुविशेषेषु मुख्याः। अग्निष्टोमादि यागादिकं भवति खलु, क्रतुविशेषः। तत्प्रतिपादकग्रन्थेषु तु गौणाः, प्रतिपादकग्रन्थेषु गौणाः। तत्र क्रतुविशेषात्मकमुख्यार्थकेभ्यः अग्निष्टोमादिशब्देभ्यः वेतितरि प्रत्ययाः भवन्ति इत्यर्थः। अनन्तरम् अग्निष्टोमादि क्रतुप्रतिपादकग्रन्थेषु लक्षणया विद्यमानेभ्यः तु तेभ्यः अध्येतरि। अध्येतरि इत्यपि अर्थे भवति वेदितरि एतयोः द्वयोः अर्थयोः किं भवति? तत्र अग्निष्टोमशब्दात् ठक् कित् अस्ति, आदिवृद्धि अग्निष्टोम, ठक् प्रत्ययस्य इक आदेशः, अग्निष्टोम इक, यस्य यदि च इति अकारलोपः, अग्निष्टोम इक, अग्निष्टोमिक इति शब्दः। अग्निष्टोमिकः इति अस्ति। एवमेवम् अग्रिममस्ति। अग्रिमम् इतोपि एकः शब्दः दत्तः अस्ति, वाजपेयिकः। वाजपेयिकः, वाजपेयमिति यागः अस्ति, वाजपेययज्ञमस्ति। तर्हि वाजपेयस्य, वाजपेयम् अधीते वेद वा, वाजपेयम् अधीते अथवा वाजपेयं वेति वेद इत्यर्थे वा, वाजपेयम् अधीते अथवा वाजपेयं वेति इत्यर्थे वाजपेय शब्दात् ठक् इक आदेशः, वाजपेय इक, यस्य च इति अकारलोपः, वाजपेय इक, वाजपेयिक। उक्तम्, उक्तं नाम सामविशेषः, तल्लक्षणपरो ग्रन्थविशेषो लक्षणया उक्तम्। उक्तशब्दस्य सामविशेषः, तर्हि तल्लक्षणपरः ग्रन्थविशेषः। तल्लक्षणपरः इति उक्तलक्षणपरः, उक्तो नाम सामविशेषः, तल्लक्षणपरः ग्रन्थविशेषः लक्षणया उक्तम्। तर्हि उक्तम् अधीते वेद वा इति औक्तिकः। यः उक्तं जानाति अथवा यः उक्तम् अधीते इत्यर्थे उक्तशब्दात् ठक् ठक् भवति। इक आदेशः, उक्त इक, आदिवृद्धि औक्त इक, यस्य च इति अकारलोपः, औक्त इक औक्तिक एवमस्ति।
इदानीं वयम् अत्र तिष्ठामः। अग्रिमं श्वः पश्यामः।